श्रीगुरुभ्यो नमः। जय श्रीराम। अभिवादये। अस्माकं कथाकुटीरं प्रति पुनः सुस्वागतम्। आगच्छन्तु सर्वेपि। अद्य कश्चन सुन्दरीं नूतनां च कथां प्रवक्ष्यामि। यथा मया पूर्वमेव उक्तमासीत्, अस्य कथाकथनकुटीरस्य मुख्य उद्देश्यद्वयं वर्तते। तच्च प्रथमतः कथाकथनपूर्वकं संस्कृतसम्भाषणकौशलस्य अभिवृद्धिः, द्वितीयं च ये एतासु कथासु अमूल्यलक्षणानि अपि च ये महागुणानि च सन्ति तेषाम् अस्माकं जीवनेषु परिपालनम् इति। भवतु, आगच्छन्तु, इदानीं कथाश्रवणं कुर्मः। यदा सर्वेपि वानराः अंगदस्य आधिपत्ये समुद्रतीरं प्रति सीतान्वेषणं कुर्वन् गतवन्तः, तथा ते गृध्रस्य सम्पातेः सकाशात् ज्ञातवन्तः यत् सीतामाता समुद्रस्य अन्यस्मिन् तीरे लङ्कापुरे अस्ति इति। तदा एषा समस्या उत्थिता। सा च एवमासीत् यत् इदानीम् इदम् अर्णवं तु शतयोजनविस्तीर्णमस्ति। अस्य लङ्घनं कः वा करोति? सीतामातुः दर्शनं कथं वा लभ्यते इति। तदा सर्वेपि वानराः अशक्ताः जाताः। किन्तु अस्माकं जाम्बवान् अस्ति ननु, तस्य पार्श्वस्थं हनूमन्तं दृष्ट्वा सः चिन्तितवान् यत् अस्मासु यः कोऽपि अस्य लवणार्णवस्य शतयोजनविस्तीर्णस्य समुद्रस्य लङ्घनं कर्तुं समर्थः अस्ति नाम सः मारुतिः एव इति। तथा सः हनुमते उपदेशं कृतवान्। तस्मात् हनुमते आत्मनः पराक्रमस्य, वीर्यस्य, धैर्यस्य, शौर्यस्य च पुनस्मृतिः आगच्छति। तथा सः दीर्घदेहः भूत्वा तत्र संस्थं महेन्द्राचलम् आरुह्य सः एकवारं समुद्रं प्रति एकवारं दृष्टिं प्रसारयति। तत्र वाल्मीकिमहर्षेः वर्णनम् एवमस्ति यत् गवाम्पतिरिवा बभौ नाम यदा हनुमान् तत्र स्थितः आसीत् ननु, सः मत्तः वृषः इव भाति स्म। अस्माकं ज्ञायते यत् हनुमति धृतिः, सेल्फ कॉन्फिडेंस नाम गुणम् आसीत्। So because of this we can understand that Hanuman had this guna named dhriti, which was self confidence, saying that I can complete this work, I can complete my goal, I can achieve my goal. पश्चात् हनुमान् वदति, यदि अहं लङ्कापुरे सीतामातुः दर्शनं न प्राप्नोमि तर्हि 14 भुवनेषु अपि तस्याः अन्वेषणं कृत्वा दर्शनं सम्प्राप्य एव प्रत्यागच्छामि इति। तथा च सः रामस्य स्मरणं कृत्वा समुद्रलङ्घनं प्रारभति। मार्गे गच्छन् गच्छन् कश्चन पर्वताकारं समुद्रात् बहिः आगच्छन् भवति। हनुमान् चिन्तयति, अहो, इदानीमेव मया कार्यं प्रारब्धं, किन्तु इदं विघ्नमागतं, किं वा करवाणि इति। तस्मात् सः तस्य विघ्नस्य भेदनं कर्तुं चिन्तितवान्, मुष्टेः च चालनं कृतवान्। किन्तु सः पर्वतः उवाच यत् स्वामिन्, अहं शत्रुः नास्मि, अहं मैनाकः, भवतः पितुः वायुदेवस्य मित्रं, भवते प्रत्युपकारं कर्तुं समुद्रेण आदिष्टः अत्र आगतोऽस्मि, कृपया मम आतिथ्यं स्वीकरोतु इति सः प्रार्थयति। किन्तु हनुमान् वदति, अयि मैनाक, भवतः संलक्षणेन, भवतः उपकारेण च अतीव सन्तुष्टोऽस्मि, किन्तु अहमिदानीं रामकार्ये निरतोऽस्मि, मम विश्रान्तिस्वीकरणार्थं समयं न वर्तते, तस्मात् अहं गत्वा आगच्छामि इति सः अतीव रम्येण विधिना तस्य आह्वानं निराकृत्य अग्रे गच्छति। अत्र अस्माकं ज्ञायते यत् हनुमति दृष्टिः नाम द्वितीयमहागुणम् अस्ति इति। So because of this we can understand that Hanuman had this Dvitiya Mahaguna, this second Mahaguna called Drishti. That is the focus in the karya which you are doing and the ability to resist all the
attractions that you generally tend to get attracted towards. अपि च यदा हनुमान् अग्रे गच्छन् आसीत् एका जलचरप्राणिः बहिः आगता तस्याः नाम नागमाता सुरसा इति सा देवैः हनुमतः परीक्षां कर्तुं सम्प्रेषिता सा च बहिः आगत्य वदति अयि वानर निरीक्षां कुरु अस्मिन् समुद्रभागे यः सञ्चारं करोति ननु सः मम आहारः भविष्यति इति देवैः वरप्रदानं कृतं मह्यं तस्मात् मम मुखप्रवेशं कुरु इति सा आदेशं करोति किन्तु हनुमान् वदति मातः क्षन्तव्योऽहं सामान्येन भवत्याः आज्ञायाः परिपालनं करोमि स्म किन्तु इदानीं रामकार्ये निरतोऽस्मि कार्यं समाप्य अवश्यं भवत्याः आहारं भविष्यामि इति सः वदति किन्तु सुरसा वदति नैव भवती मम कथं विश्वासः भवेत् नैव इदानीमेव मम मुखप्रवेशं करणीयमिति तथा हनुमान् 10 योजनानि यावत् बृहत् भवति किन्तु सुरसा 20 योजनानि यावत् मुखमुद्घाटयति हनुमान् 30 योजनानि यावत् वर्धयति नाम सुरसा मुखं तु 40 योजनानि यावत् उद्घाटयति एवं यदा भवति अस्माभिः ज्ञातव्यं यत् we have to understand here that the opening of Surasa's mouth, the length of Surasa's mouth increasing represents that our wants, the more our wants get, and Hanuman's increasing in size represents that the need of giving more time and energy for the wants and needs we have. Tasmat Hanuman kim karoti अंगुष्ठमात्र रूपं धृत्वा तस्याः मुखं प्रविश्य बहिरागच्छति अत्र मतिः इति गुणम् अस्माकं ज्ञायते here we can observe in Hanuman the guna called mati which is the intellect that enables you to minimize your wants and needs and give quality and maximum time to the work which you are set and which to the goal which you have set for yourself to reach your goal. Because Surasa vadati अयि हनुमन् देवैः भवत् परीक्षां कर्तुं सम्प्रेषिता अस्ति भवान् परीक्षायाम् अवश्यम् उत्तीर्णोऽसि तस्मात् विजयी भव इति सा आशीर्वचनं कृत्वा अग्रे प्रेषयति यदा हनुमान् पुनः अग्रे गतवान् तथा तस्य अधः पतामि वा इति किञ्चित् शङ्का जाता तथा सः परितः दृष्ट्वा एवं चिन्तयति अहो मया इदं किमर्थं न चिन्तितम् अत्र सुग्रीवेण पुरा एव उक्तमासीत् यत् सिंहिकाभिधा कश्चन छायाग्राही राक्षसी वर्तते इति सा मनुष्याणां प्राणिनां च छायां गृहीत्वा तेषां भक्षणं करोति तस्याः हननम् अवश्यं करणीयमिति सः चिन्तयति पश्चात् सः तस्याः उदरं प्रविश्य तां भित्त्वा बहिः आगच्छति एवं हनुमतः चतुर्थमहागुणं दाक्ष्यं च प्रदर्शितम् So here we can learn that Hanuman had this fourth Mahaguna called Dakshya, which means the ability to just ruthlessly kill, destroy and stay away from evil distractions and the total evil distractions and evil stuff. Evam Hanumati idam Mahaguna Chatushtayamopi drishyate. Paschattu katham vayam janamaha eva Hanumatah Sitamatuhu darshanam bhavati. रामेण रावणस्य हननं च सह कारयति पुनः अयोध्यामागत्य सीतारामयोः पट्टाभिषेकं च भवति एवम् अस्माकम् एषा कथा सुपरिचिता एव किन्तु अस्यां ज्ञातकथायाम् अज्ञातविषयान् इदानीं पश्यामः यत् धृतिः दृष्टिः मतिः दाक्ष्यं च इति गुणचतुष्टयमस्ति so these four mahagunas that is dhriti drishti mati and dakshya they are the attributes of an achiever which means if anybody wants to achieve a goal or if they want to complete their purpose then they should have these four mahagunas. So let's recap quickly on what these four mahagunas are. Dhriti, that is the self-confidence in oneself saying I can do this, I am great at doing this and I will surely complete this task. And the second mahaguna is drishti,
That is the focus in the task which you are doing and the ability to resist unwanted distractions. And the third one is mati, that is the intellect that enables you to minimize your wants and needs and give quality and maximum time to whatever goal you have set for yourself. And the fourth one is dakshya, that is the ability to ruthlessly get rid of, kill, and stay away from evil distractions. So, by the grace of Lord Hanuman and Rama, let us imbibe and ignite these four qualities in our own lives and become successful in whatever goals we have set for ourselves. Before concluding this episode, I would like to offer to Hanuman a shloka I have written on him, describing him as the person possessing these four Mahagunas, which is written in the Shardula Kriya Chandas. Adyagre yagavam patirnanu yatha, Adyagre yagavam patirnanu yatha, Adyagre yagavam patirnanu yatha, Dhritya yuto rajate, Mainakadriphaladi sevanamaho, Yastyaktavan drishtiman, Matya yasvasagya viknamatulam, Jitva tatha simhikan, Jitva tatha simhikan, Jitva tatha simhikan, Dakshena piya samjahara satatam, Tam Ramadutam bhaje, Tam Ramadutam bhaje. Jai Shri Ram. Punarmilamaha.